मंगलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती अनुजाय सार्वभौमाय मंगलम। बोल राजा रामचंद्र महाराज की जय। Dear devotees, today is Sri Rama Navami, so now we are going to chant Ramayana in this small form, like Sankshepa Ramayana, not big Ramayana. So now we are going to do that Sankshepa Ramayana Parayana. So those who have time, they can also chant this Sankshepa Ramayana. Everyone can Google it, Sankshepa Ramayana. Now we are going to chant that Sankshepa Ramayana, Ramacharitra. So in this Ramayana we can see his birth and everything, Sita Rama Kalyanam, everything. So very much powerful Ramayana. Now we are going to read this Ramayana. So now we are doing Sankalpam. So if anyone wants to take Sankalpam for this Ramayana, they can ask us, so we can take your names in this Sankalpam. Om Asya Sri Bhagavato Deva Devottamasya Srimad Kodi Brahmanda Najakasya Deva Devasya Jagat Kudumbinaha Jagat Drakshanarthan Leelayavadeepnasya Akhila Heja Pratyanika Kalyana Gunaikadanasya Apara Karunya Sausilya Vatsalya Udarya Aishwarya Saundarya Mahodadhehe Jagat Kudumbinaha Jagat Drakshanarthan Leelayavadeepnasya Sri Sita Lakshmana Hanumat Sameta Sri Kodanda Ramachandra Swamin Tvat Krupaya Edesham Bhakta Jananam. All of you say Mama. Mama. Anyone wants to take Sankalpa? Say Mama. Mama. Edesham Bhakta Jananam Sarvasam Prajanam Sarvesham Praninam Cha Kshemasthirya Dhairya Virya Vijaya Bhajayurarogya Aishwarya Dhanadhanya Gruha Bhuputra Pautra Avichinna Santata Sthira Jivatvada Siddhyartham Dhanakanaka Vastu Vahana Tejo Lakshmi Abhivridyartham Adityadi Navagraha Anukulyada Siddhyartham Udyoga Vyaparadishu Dinadinabhivridyartham Jatake Sthira Sarvagraha Dosha Nivarana Artham Sarire Sthira Sarvaroga Nivarana Dvara Paripurna Ayurarogyada Siddhyartham Viseshadaha Sri Sita Lakshmana Hanumat Sameta Sri Ramachandra Swamina Divya Anugraha Prasada Phala Siddhyartham Adyadina Sri Ramanavami Parvakale Sayankale Sankshepa Ramayana Parayana Akhyan Karma Karishye Om. Sri Saile Sadaya Patram The Bhaktiyadi Gunarnam Yadendra Pravanam Vande Ramya Madaram Munim Lakshmi Nadharmarambham Nadhayamuna Madhyamam Asmadacharya Paryantam Vande Guru Paramparam Yonityamachulavaram Guralukma Rukma Vyamohadastaditarani Trunaya Mene Asmadguror Bhagavatosya Daleka Sindhoh Ramanujasya Charanau Saranam Prapadye Mada Vinayodayastamaya Vibhutihi Sarvam Yadevani Amena Maharanvayana Adyasya Nakulapade Rakulabhiram Srimattadanghayugalam Pranamami Murtha Bhutam Sarascha Mahalakvaya Bhattanatha Sri Bhakti Sarakula Sekhara Yogi Vahan Bhaktanghrirenu Parakala Yadendra Mishran Srimat Parankusamunim Pranadosmi Nityam Pitamahasyapi Pitamahaya Praseta Sadesha Phalapradaya Sri Bhashyakarottama Deshikaya Sri Saila Purnaya Namo Namastaye Suklam Varadharam Vishnum Sasivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnopasantaye Yasyat Viradavaktradyah Parishadyah Parasyatam Vignan Vighanti Sadatam Vishwaksenandamashraye Jnananandamayan Devam Nirmalasphadikakrutim Adharam Sarva Vidyanam Hayagrevam Upasmahe Abhangulakaladana Sthula Lakshatvaniyuse Tungaya Mahase Tasmai Turangaya Mukhe Namaha Kujantam Rama Rameti Madhuram Madhuraksharam Arupya Kalila Sakham Vande Valmiki Gokilam Valmiki Munisimhasya Kavi
कवितावनचारिणः शृण्वन् रामकथानादं को न याति वराङ्गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम् गोष्पलीकृतवारासिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पलीकृतसागरं त्रिणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वारात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोदवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कान् नमामिनं प्राञ्जलिराञ्जनेयम् आञ्जनेयमणिमाडलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजातजलमूलवासिनं भावयामि भवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पारं पदमेव वा स याति ब्राह्मणस्थानं ब्रह्मणा पूज्यते सदा वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुरातिभुवनं पुण्य रामायणमहानदी श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवं यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैः अत्यन्तशोभद्रवं संसारं समिहाय गच्छति पुमान् विष्णोः पदं शाश्वतं तदुपगतसमाससन्धियोगं सममधुरोपनदार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसस्तवधन्निशामयध्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहमरविन्ददलायराक्षं रामं निशाचरविनाशकरं नमामि वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलनम् धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषेता प्रतिद्वन्द्वः शरैनं जहिरावणिम् तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् श्रीरघुनन्दनपरब्रह्मणे नमः तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् ॐ तस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढो व्रतः चारित्रेण सको युक्तः सर्वभूतेषु बोधितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् कोजितक्रोधोद्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे येजनिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति वाचा मन्त्र्या प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्धिवादैर्युक्तः श्रूयतान्नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैश्रुतः नियतात्मा महावीर्योद्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महामनुः महोरस्को महेश्वासो
वासु गूढचतुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् मीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः सुजर्वस्य समाधिमः प्रजापति समश्रीमान् धारारिगुणिशूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिवान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वधमश्चैव सदैकप्रियदर्शनः सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनतेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी परमेण मयाचत विवासनं च रामस्य भरतस्याभिषेचनं तस्य वचनाच्चैव धर्मपाशेन संयुतः विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरो प्रतिज्ञामनुपालयन् निर्वचननिर्देशात् कैकेय्याः प्रियकारणात् व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरन्दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमादेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधू सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुकुतो दूरं पित्रा दशरथेन च शृङ्गिवेरपुरे सूत्रं गङ्गाकूले व्यसर्जयत् गृहमासार्य धर्मात्मा निषादाधिपतिं प्रियं गृहेण सहितो रामो लक्ष्मणेन च सीतया देवनेन वनं गत्वा नदीस्तीर्त्वा बहूदका चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् द्रव्यमावसथं कृत्वा रममानावनेत्रयः देवगन्धर्वसङ्कासाः तत्र तेऽन्यवसन् सुखम् चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतम् मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः निरीक्ष्यमाणो राज्याय नैक्षद्राज्यं महाबलः स जगामवनं वीरो रामपादप्रसादकः तत्त्वादु समहात्मानं रामं सत्यपराक्रमम् अयाचभ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः नचैच्छत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुरीक्षणं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवदनाच्चैव जग्राहेन्द्रं शरासनम् खड्गं च परमप्रीतः तूणीजाक्षयसायकौ वसतस्तस्य रामस्य वने वनजरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् तेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसा ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तत्रैव वसता जनस्थाननिवासिनी निरूपिता शूर्पणखा राक्षसी कामरूपिणी ततःशूर्पणखावाक्यात् उद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसम् विजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिना राक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततोऽग्नादिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास
बहुशो मारीचेन सलामनः विरोधो बलवता क्षमो रावणतेन ते अनाकृष्य तु दत्त्वाक्यं रावणः कालचोदितः जगामसः मारीचः तस्याश्रमबलं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजः जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् गृध्रश्च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिली राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनम् तन्निहत्य महाबाहुः ददाह स्वर्गतश्च सः चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिगुणाम् अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः सवर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय ददत्सर्वं शंसत्राणो महाबलः आदितस्तद्यथा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनं प्रति रामायावेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तथा वालिवधं श्रुत्वा वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् विस्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चक्षेप सम्पूर्णं दशयोजनम् विभेद च पुनः सालान् सप्तैकेन महेशुना गिरिं प्रसादलं चैव जनजन् प्रत्ययं तथा ततः प्रीतमनास्तेन विश्वस्तः स महाकविः किष्किन्धां रामसहितो जगाम च गुहां तथा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजघान जगत्त्रैणं शरैणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयते सत सर्वान् समानीय वानरान् वानरऋषभः दिशः प्रस्थापयामास दिदृक्षुरजनकात्मजा ततो गृध्रस्य वचनात् सम्पादेर्हनुमान् बले शतयोजन विस्तीर्णा पुप्लुवे लवनार्णवे तत्रङ्कां समासाद्य पुरीं रावणपालिताम् ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गता निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरम् अक्षञ्च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा वैतावहात्वरात् वर्षयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया ततो जग्मा पुरीं लङ्कां ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरामायान् महाकविः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणम् न्यवेदयतमेजात्मा दृष्टासीदेति तत्परः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरीरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पदेः समुद्रपतनाच्चैव नलं सेतुमकारयते तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां क्रीडामवावत् तामुवाच ततो रामः परुषं जनसंसदि अमृश्यमाना सा सीता विवेहज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषा बभो रामः सम्प्रहृष्टः पूर्यः सर्वदैवतैः कर्मणादेन महदा त्रैलोक्यं सचराचरम् सदेवर्षिगणं दुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सहृद्वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके
वाल्मीकं रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारभ्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटान् हित्वा भ्रातृभिः सहितो नघः रामस्सीतामनुप्राप्य राज्यं पुनरवाप्तवान् हृष्टो मुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षय भयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न पातजं भयं किञ्चित् नाभिज्वरकृतं तथा न चाभिक्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राक्षानि धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदम् यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते वेदराख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वाग्रशभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् मणिजनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् पठन् द्विजो वाग्रशभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् मणिजनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् श्री श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे श्रीरामायणकथा संक्षेपो नाम प्रथमः सर्गः श्रीरघुनन्दनपरब्रह्मणे नमः एवमेतत्पुरावृत्तम् आख्यानं भद्रवस्तुतः प्रव्याहतविश्रद्धं बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम् लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्देवरस्यावं हृदयस्थो जनार्दनः कालेवरषुडवर्जन्यः पृथिवी सस्यशालिनी येषोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भजाः कावेरीवर्धनां काले काले वर्षडुवासवः श्रीरङ्गनाथो जयत श्रीरङ्गश्रीश्च वर्धताः स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महिषाः ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनोजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघस्यामलमूर्तये मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपदे भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया अमृताखिललोकाय रामभद्राय मङ्गलम् यज्ञसाते गवासाय चित्रकूटविहारिणे सेव्याय सर्वजमिनां धीरोदानाय मङ्गलम् सौमित्रिणा च जानक्य चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरसत्रवे दीर्घराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं सबरीदत्त फलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम् हनुमत्समवेदाय हरीशाभीष्टदायिने बालिप्रवहनायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे राक्षसराजाय रणधीराय मङ्गलम् आसाद्य नगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराज राजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् विलक्षणबलभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि